प्रधानमंत्री केरल राज्यस्य तिरुवनन्तपुरम स्थले विक्रम साराभाई अंतरिक्षकेन्द्रे सम्बद्धाः प्रायः 1800 कोटि मुद्रायाः व्ययेन विकसिताः महत्वपूर्णाः परियोजनाः उद्घाटयेत्। विक्रम साराभाई इति अंतरिक्षकेन्द्रमुपेत्य प्रधानमंत्री तत्र गगनयान मिशन इत्येतस्य अभियानस्य समीक्षामपि कुर्यात्। केरल यात्रायाः अनन्तरं प्रधानमंत्री मोदी तमिलनाडु राज्ये 17 कोटितः अधिक राशिमितानां अनेकासां परियोजनानाम् उद्घाटनं शिलान्यासं च कुर्यात्। तिरुपुर जनपदे तावत् विशाल जनसभामपि सम्बोधयेत् प्रधानमंत्री। राज्यत्रये व्यापृतेषु 15 राज्यसभासनेषु अद्य मतदानं, सायंकालं यावत् परिणामोद्घोषणा। 55 आसनेभ्यः 41 आसनेषु निर्विरोधं सञ्जातं निर्वाचनम्। भाजपेति दलस्य कोलकाता नगरे त्रिदिवसीयं प्रदर्शनम् अद्य। दलस्य पश्चिमबंगाले एकांशेन समं सन्देशखाली इति स्थलस्य महिलाः अपि प्रदर्शने भवेयुः सम्मिलिताः। फिलिस्तीन देशे प्रधानमन्त्रिणं समेत्य सकलेन अपि मन्त्रिमण्डलेन प्रदत्तं त्यागपत्रम्। गाजा युद्धमालक्ष्य उत्थापितः महान् पदक्रमः। हमास विजये नवप्रशासनस्य संघटनार्थं जायमाना चर्चा। अभिवादे, अहमस्मि नीतीश भारद्वाजः। अत्र भवतां स्वागतम् एतस्मिन् डीडी न्यूज़ वार्ताप्रसारणे। अथ वार्ताः विस्तरेण। प्रधानमंत्री नरेंद्र मोदी अद्य केरल राज्यं गच्छेत्। अत्रान्तरे सः राज्ये भारतीयान्तरिक्षानुसन्धान संघटन सम्बद्धाः 3 परियोजनाः उद्घाटयेत्। एतासु परियोजनासु सतीश धवनान्तरिक्षकेन्द्रं श्रीहरिकोटास्थले, PSLV एकीकरण सुविधा, तिरुवनन्तपुरम इत्यत्र ट्राइसोनिक विंड टनल इत्यादयः परियोजनाः समाहिताः सन्ति। अवधेयं यत् एतासां परियोजनानां विकासः अन्तरिक्षक्षेत्राय विश्वस्तरीय प्राविधिक सुविधानां प्रापणार्थं विहितः अस्ति। स्वीये यात्रावधौ प्रधानमंत्री मोदी विक्रम साराभाई अंतरिक्ष केन्द्रमपि गच्छेत्, यत्र सः मानवान्तरिक्ष उड्डयन कार्यक्रमस्य गगनयानाभियानस्य समीक्षां कुर्यात्। गगनयान मिशन इति भारतस्य प्रथमं मानवान्तरिक्ष उड्डयनाभियानमस्ति। एतस्य अभियानस्य कृते विभिन्नेषु भारतीयान्तरिक्षानुसन्धान केन्द्रेषु व्यापकसज्जताः विधीयमानाः सन्ति। प्रधानमंत्री नरेंद्र मोदी अद्य केरल राज्यानन्तरं तमिलनाडोः यात्रायै यास्यति। प्रधानमंत्री मेदुरै नगरे भविष्य निर्माणम् ऑटोमोटिव MSME इत्यस्य उद्यमेभ्यः आंकिकीय गतिशीलता इत्यस्मिन् कार्यक्रमे भागं ग्रहीष्यति। स्वचालितवाहन निर्माण क्षेत्रे सहस्रशः सूक्ष्म लघु मध्यमोद्यमिनः सम्बोधयिष्यति। प्रधानमंत्री भारतीय वाहन निर्माण उद्योग सम्बद्धेभ्यः सूक्ष्म लघु मध्यमोद्यमेभ्यः सहायतायै उत्थानाय च संरचनानाम् आरम्भमपि करिष्यति। एतासु संरचनासु TVS ओपन मोबिलिटी प्लेटफॉर्म, TVS मोबिलिटी CII सेंटर ऑफ एक्सीलेंस इत्येते अपि सम्मिलिते स्तः। एषः पदक्षेपः सूक्ष्म लघु मध्यमोद्यमिनां विकासस्य समर्थनं, सञ्चालनम् औपचारिकं कर्तुं वैश्विक मूल्य श्रृंखलानाम् एकीकरणे प्रधानमन्त्रिणः दृष्टिकोणं सफलं कर्तुम् अग्रिमः पदक्षेपः भविष्यति। फरवरी मासस्य 28 दिनाङ्के प्रधानमन्त्री तमिलनाडु राज्यस्य थुथुकुडी क्षेत्रे प्रायः 317 कोटिमितराशेः अनेकासां विकासपरियोजनानाम् उद्घाटनं शिलान्यासं च करिष्यति। प्रधानमन्त्री थुथुकुडी इत्यत्र एकस्मिन् सार्वजनिककार्यक्रमे VO चिदम्बरनार पोतस्थले आउटर हार्बर कंटेनर टर्मिनल इत्यस्य आधारशिलामपि स्थापयिष्यति। प्रधानमंत्री तमिलनाडु राज्ये प्रायः 86,500 कोटि रूप्यकाणां राशेः विकसितानां 4 मार्गपरियोजनानां लोकार्पणं करिष्यति। प्रधानमंत्री नरेंद्र मोदी तिरुपुर जनपदे विशाल जनसभामपि सम्बोधयिष्यति।
भारतीयान्तरिक्षानुसन्धान संघटनस्य अध्यक्षः एस् सोमनाथः उक्तवान् यत् प्रधानमन्त्री नरेन्द्र मोदी गगनयानस्य प्रगतिम् अवलोकयितुम् इसरो इत्यत्र स्थितं विक्रम साराभाई केन्द्रं समायाति इति एतत् अस्माकं कृते सम्मानप्रदा वार्ता अस्ति। अत्रान्तरे प्रधानमन्त्री मोदी भारतीयान्तरिक्षानुसन्धान संघटनस्य तिस्रः महत्वपूर्णसुविधाः अपि राष्ट्राय समर्पयिष्यति। Happy occasion for all of us when our Honorable Prime Minister Sri Narendra Modi ji is visiting Vikram Sarabhai Space Center, one of the center of ISRO, for review of the progress of Gaganyaan, as well as to see in person all the work that you have done in the last few years for the speeding up the Gaganyaan program. And he is also meeting the astronaut designates, and more importantly, he is also dedicating 3 important high-value facilities to the nation in the space sector. The first one being the PSLV integration facilities at Satish Dhawan Space Center, Sriharikota, which is primarily built for increasing the launch frequency of PSLV and also make it accessible for private people when they build the PSLV. The second facility is at ISRO Propulsion Complex, Mahendragiri, for supporting the development of the semi-cryogenic engine and stage, for making the rockets more powerful, put more payload in space. So that facility is also being dedicated. The third is the trisonic wind tunnel, which is being commissioned at the Vikram Sarabhai Space Center for testing rockets and fighter aircrafts for the aerodynamic characterization when they go through the speeds much higher than the speed of sound. So to measure that using models, we can actually test them. प्रधानमन्त्रिणः नरेन्द्र मोदिनः तमिलनाडु यात्रामुद्दिश्य राज्ये भाजपादलस्य महासचिवः उक्तवान् यत् जनेषु अत्यन्तम् उत्साहः अस्ति। सममेव सः उक्तवान् यत् प्रधानमन्त्रिणः यात्रया तमिलनाडोः राजनीतिकस्थितिः अपि परिवर्तयिष्यते। ऐसा लग रहा है कि जैसे कि तमिलनाडु में 100 दिवाली जैसा मनाएंगे ना, उस तरह के माहौल है। हमें दिल खोल के हम कह रहे हैं कि इतना माहौल हमने जिंदगी में कहीं नहीं देखा। तो ऐसा त्योहार जैसा हम मना रहे हैं। मैं सिर्फ अकेला मैं नहीं, पूरा ये तमिलनाडु का हर एक जन त्योहार जैसे मना रहे हैं। बहुत खुश लग रहे हैं हम सब के दिल में। और जैसे आप देख रहे हैं कि इतने लाखों संख्या में हमने चार्ज डाले है, और इसके बाद जो तमिलनाडु का पॉलिटिकल सिचुएशन जो बदलेगा उसका बहुत इंतजार कर रहे हैं हम सब। प्रधानमन्त्री आभासीय माध्यमेन रेल विभागस्य एकस्मिन् कार्यक्रमे ह्यः सम्मिलितः अभवत्। प्रधानमन्त्रिणा 54 रेल स्थानकानां पुनर्विकासस्य शिलान्यासं, पुनर्विकसित विश्वस्तरीय गोमती नगर रेल स्थानकस्य उद्घाटनं, 15 शताधिक सेतूनां भूतल पारगमन मार्गाणां शिलान्यासं च कृतवान्। कार्यक्रमात् 11 मुख्यमन्त्रिणः, 20 राज्यपालाः, उपराज्यपालाः, नैकाश्च सांसदाः सम्मिलिताः अभवन्। तीसरे टर्म की शुरुआत जून महीने से होने वाली है। अभी से जिस स्केल पर काम होना शुरू हो गया है, जिस स्पीड पर काम होना शुरू हो गया है, वो सबको हैरत में डालने वाला है। कुछ दिन पहले मैंने जम्मू से एक साथ आईआईटी, आईआईएम जैसे दर्जनों बड़े शिक्षा संस्थाओं का लोकार्पण किया। कल ही मैंने राजकोट से एक साथ 5 एम्स और अनेक मेडिकल संस्थानों का लोकार्पण किया। और अब आज का ये कार्यक्रम है, आज 27 राज्यों के करीब 300 से अधिक जिलों में 550 से ज्यादा रेलवे स्टेशनों के कायाकल्प का शिलान्यास हुआ है। आज यूपी के जिस गोमती नगर रेलवे स्टेशन का लोकार्पण हुआ है, वो वाकई कमाल का दिखता है।
केन्द्रीय गृहमन्त्री अमित शाह अद्य गुजरात यात्रां करिष्यति। अमित शाह अद्य अहमदाबाद, कलोल, गांधीनगरेषु विभिन्न कार्यक्रमेषु सम्मिलितः भविष्यति। गृहमन्त्री श्रीदशकोशी कड़वा पाटीदार समाजेन आयोजितस्य रजत जयंती महोत्सवस्य अवसरे 25तमे सामूहिक विवाह समारोहे सम्मिलितः भविष्यति। अमित शाह कपिलेश्वर महादेव मन्दिरे दर्शनं पूजनं च करिष्यति। एतदतिरिक्तम् अमित शाह गांधीनगर नगर निगम विभिन्न विकासकार्याणां शिलान्यासं लोकार्पणमपि करिष्यति। राज्यत्रये व्यापृतेषु 15 राज्यसभासनेषु अद्य प्रातः 9 सायं 4 यावत् मतदानम् आयोजयेत्। एतेषु उत्तरप्रदेशस्य 10, कर्णाटकस्य 4 अथ हिमाचलप्रदेशस्य 1 आसनाय मतदानम् अनुष्ठीयात्। ततः अनन्तरं च मतगणना भविष्यति। सायंकालं यावत् परिणामोद्घोषणा अपि विधास्यते। अवधेयं यत् इतः पूर्वं 56 आसनेभ्यः 41 आसनेषु निर्विरोधं निर्वाचनं सञ्जातमासीत्। महिलानाम् उत्पीडनार्थं पश्चिमबङ्गालस्य सन्देशखाली इति स्थलं सततं ज्वलति। प्रकरणे ममता प्रशासनं विरुध्य भाजपादलं कठोराचरणम् उत्थापयति। अत्रान्तरे भाजपेति दलस्य कोलकातानगरे अद्य 3-दिवसीयं प्रदर्शनम् आयोजयिष्यति। दलस्य पश्चिमबङ्गाल एकांशेन समं सन्देशखाली इति स्थलस्य महिलाः अपि प्रदर्शने सम्मिलिताः भवेयुः। प्रसिद्धस्य गायकस्य पंकज उधास इत्येतस्य अद्य मुम्बईनगरे अन्तिमसंस्कारः विधास्यते। सुदीर्घकालतः रोगेण पीडितः 72-वर्षीयः पंकज उधासः गतदिने निधनं गतः। सः 2016 वर्षे पद्मश्री इति सम्मानेन सम्मानितः आसीत्। पंकज उधासस्य चिट्ठी आई है, चांदी जैसा रंग है तेरा, आहिस्ता इति सन्निभानि गीतानि अस्माभिः सदैव स्मरिष्यन्ते। राष्ट्रपतिना, उपराष्ट्रपतिना, प्रधानमन्त्रिणा च तदीयं निधनम् अनुशोचितमस्ति। एतत् वार्ता संस्करणम् अधुना सम्पद्यते। अभिनववार्ताभिः सह पुनः उपस्थास्यामः। तावत् मङ्गलं भूयात्।